रावणं जगतो दुष्टायुद्धाय समुपागमत् उपागम्याभिविद्राममगस्तो भगवान् ऋषि राम राम महाभावो सुलुगुह्यं सनातनम् एव सर्वानरिन् वत्सा समरे विजयस्यसि आदित्योदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चित्ताशोकप्रशमनमायुर्वर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्मे लक्ष्मीभावनः एष देवासुरगणान् लोकान् पाति गमस्थितिः एष ब्रह्मे च विष्णुश्च प्रजापतिः महेन्द्रोऽकारोऽयमस्तो मोयपापतिः पितरो वसवस्ताच्छा यस्मिनो मरुतो मनुः वायुर्वन्यप्रजाप्राणारुचिकर्ता प्रभाकरः आदित्यसौतः सूर्यः खगभूषा गवस्तिमां सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः अर्धसहस्राक्षी सप्तसप्तिर्मरीचिमां तिमिरो मदनशम्भुषष्टा मार्ताण्डं स्मां हिरण्यगर्भस्तिस्रः सप्तनो भास्करो रविः अग्निगर्भोऽतिचे पुत्रः शङ्कस्तिस्थिरनाशनः व्योमनादसमो वेदिरुद्रसामपारकः घनवृष्टिरपामित्रो विञ्जवीधिप्रवङ्गमः आतपे मण्डली मृत्युपिङ्गळः सर्वतापनः कविर्विश्वो महातेजरस्तः सर्वभवोद्भवः नक्षत्रगहताराणामल्पो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तुते नमो उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय उपसेन्मः अधरविरवधनिरीक्षरामं मुदितमनं परमं प्रविश्यमानं निशिचरपति संशयं विदित्वा सुरगणमध्यगते वसस्वरेति इति श्रीरामायणे युद्धकाण्डे सप्तोत्तरसमस्तकः सम्पूर्णं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः नमः कोदण्डहस्ताय सन्धिकृतचराय च दण्डिचाकिलदैत्याय रामापन्निवारणे ॐ तत्तत्परब्रह्मार्पणमस्तु ईश्वरार्पणमस्तु।